श्री दत्तात्रेय कवचम्। श्रीपाद पातु मे पादौ ऊरु सिद्धासनस्थितः। पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिं। नाभिं पातु जगत्स्रष्टोदरं पातु दलोदरः। कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ। स्रक्कुण्डीशूलढमरुशङ्खचक्रधरः करान् पातु कण्ठं कम्बुकण्ठः सुमुखः पातु मे मुखम्। जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक्। नासिकां पातु गन्धात्मा पातु पुण्यश्रवाः श्रुतिः। ललाटं पातु हंसात्मा शिरः पातु जटाधरः। कर्मेन्द्रियाणि पात्विषः पातु ज्ञानेन्द्रियाण्यजः। सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट्। उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रतः। अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु। वर्जितं कवचेनान्यात् स्थानं मे दिव्यदर्शनः। राजतः शत्रुतो हिंसात् दुष्प्रयोगादितो मतः। आदिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु। धनधान्यगृहक्षेत्र स्त्रीपुत्रपशुकिङ्करान् ज्ञातींश्च पातु मे नित्यं मनसूयानन्दवर्धनः। बालोन्मत्तपिशाचाभो द्युनिट् सन्दिषु पातु मां। भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः। य एतद्कवचं सन्नह्यात् भक्तिभावितः सर्वानर्थविनिर्मुक्तो ग्रहपीडाविवर्जितः। भूतप्रेतपिशाचाद्यैः देव्यैरप्यपराजितः। भुक्त्वात्र दिव्यान् भोगान् सह देहान्ते तत्पदं व्रजेत्। इति श्रीवासुदेवानन्द सरस्वती विरचितं श्रीदत्तात्रेयकवचम्।